Samkshepa Ramayana, the Ramayana in a condensed form for common public to recite in 100 shlokas written Tapo Gyani Valmiki Rishi himself in Balakanda of his Itihasa, the Ramayana, in the form of conversation between him and the great saint Sri Narada Maharishi. I understood that Narada Maharishi had learnt about Avatara of Maryada Uttama Purushottam Sri Ram and the Ramayana well before from his Pita Lord Sri Brahma. In fact, Tapogyani Valmiki to knew that for our sake it went on as Sambhashana, conversation. Kujantam Rama Rameti Madhuram Madhuraksharam Arugya Kavita Shaka Vande Valmiki Kohilam. Kujantam Rama Rameti Madhuram Madhuraksharam Aruhya Kavita Shaka Vande Valmiki Kokilam. Apatam Apahartaram Dataram Sarva Sampatam Lokabhiramam Sri Ramam Bhuyo Bhuyo Namamyaham. Apatam Apahartaram Dataram Sarva Sampatam Lokabhiramam Sri Ramam Bhuyo Bhuyo Namamyaham. Tapasvadhyaya Niratam Tapasvi Vagvidambaram Naradam Paripapracha Valmikirmuni Pungavam. Tapasvadhyaya Niratam Tapasvi Vagvidambaram Naradam Paripapracha Valmikirmuni Pungavam. Konvasmin sapratan loke gunavan kascha viryavan dharmagyascha kritagyascha satyavakyo dridhavratah. Konvasmin sampratam loke gunavan kascha viryavan dharmagyascha kritagyascha satyavakyo dridhavratah. Charitrena cha ko yuktah sarvabhuteshu ko hitah vidvan kah kah samarthascha kaschaikapi priyadarshanah. Charitrena cha ko yuktah sarvabhuteshu ko hitah vidvan kah kah samarthascha kaschaika priyadarshanah. Atmavan ko jidakrodah dutiman ko nasuyakah kasya bibhyati devascha jataroshasya sayyuge. Atmavan ko jidakrodah dutiman ko nasuyakah kasya bibhyati devascha jataroshasya sayyuge. Etadicchāmyaham shrotum parang kautuhalam hi me maharshe tvam samarthosi jnatimeva vidannaram. Etadicchāmyaham shrotum parang kautuhalam hi me maharshe tvam samarthosi jnatimevam vidannaram. Shrutva chaitatrilogyagyah Valmike naranarado vachah. Shrutva chaitatrilokyagyah Valmikernarado vachah. Shruyatamiti chamantraya praharshto vakyam abravit. Shrutva chaitatrilokyagyah Valmikernarado vachah. नारदो वचः श्रूयतामिति चामन्त्रय प्रहृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतान्नरः। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा शैर्युक्तः श्रूयतान्नरः। इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः धृतिमान् धृतिमान्यशी। इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः धृतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः। महोरस्को महेश्वासो गूढजत्रररिन्दमः अजानुबाहुः सुशिराः सुललाटः सुविक्रमः। महोरस्को महेश्वासो गूढजत्रुररिन्दमः अजानुबाहुः सुशिराः सुललाटः सुविक्रमः। समः समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्। पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्। पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः। धर्मः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान्। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान्। प्रजापतिः समः श्रीमान् दाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। प्रजापतिः समः श्रीमान् दाता रिपुनिषूदनः दाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेदवेदाङ्गतद्वज्ञः धनुर्वेदे च निष्ठितः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेदवेदाङ्गतत्मज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्। सुविलोकसाधुः सुविलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्। स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदाभिगत्सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सर्वगप्रियदर्शनः सर्वदाभिगतसद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः। स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव। स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव। विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः विषमः धनदेन समत्यागे सत्ये धर्मैवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं धनदेन समस्त्यागे सत्ये धर्मैवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। Continued.